संभाषण संस्कृतं वार्तावाहिनी संभाषण संस्कृतं वार्तावाहिनी कन्वर्सेशनल संस्कृत रेडियो ब्रॉडकास्ट अपेक्षाः पूरयिष्यति लघु संस्कृत संभाषणं फुल्फिल्लिंग एक्सपेक्टेशंस ए शॉर्ट संस्कृत डायलॉग मुख्याध्यापकः छात्राः एका सन्तोषवार्ता अस्ति यः अस्माकं राज्यस्य मुख्यमन्त्री अस्ति तस्य जन्मदिनम् अस्ति सः अतीव दयालुः अस्ति उदारः अपि अस्ति मुख्याध्यापकः छात्राः एका सन्तोषवार्ता अस्ति यः अस्माकं राज्यस्य मुख्यमन्त्री अस्ति तस्य जन्मदिनम् अस्ति सः अतीव दयालुः अस्ति उदारः अपि अस्ति हेडमास्टर स्टूडेंट्स I have some joyful news. Today is the birthday of the Chief Minister of our state. He is extremely kind-hearted and generous. छात्राः श्रीमन् ध्वनिवर्धकः सम्यक् नास्ति अन्ते न श्रूयते. Students, sir, the loudspeaker is not working properly. We can't hear you clearly at the back. छात्राः श्रीमन् ध्वनिवर्धकः सम्यक् नास्ति अन्ते न श्रूयते. मुख्याध्यापकः अस्तु उच्चैः वदामि किं श्रूयते इदानीं. मुख्याध्यापकः अस्तु उच्चैः वदामि किं श्रूयते इदानीं. हेडमास्टर ऑल राइट, I will speak louder. Can you hear me now? छात्राः आम् श्रूयते. Students, yes, we can hear you. मुख्याध्यापकः सः मुख्यमंत्री महाशयः अस्माकं शालायाः शिक्षकेभ्यः अमूल्यानि वस्त्राणि दत्तवान्. शिक्षिकाभ्यः शाटिकाः दत्तवान्. प्रौढशालायाः छात्रेभ्यः समवस्त्राणि दत्तवान्. प्राथमिकशाला छात्रेभ्यः पुस्तकानि दत्तवान्. मुख्याध्यापकः सः मुख्यमंत्री महाशयः अस्माकं शालायाः शिक्षकेभ्यः अमूल्यानि वस्त्राणि दत्तवान्. शिक्षिकाभ्यः शाटिकाः दत्तवान्. प्रौढशालायाः छात्रेभ्यः समवस्त्राणि दत्तवान्. प्राथमिकशालाछात्रेभ्यः पुस्तकानि दत्तवान्. Headmaster, the Honorable Chief Minister has given precious clothes to the teachers of our school. To the women teachers, he has given saris. He has also provided uniforms to the students of the high school and books to the students of the primary school. छात्राः श्रीमन् बालेभ्यः सः किं दत्तवान्. Students, sir, what has he given to the younger children? छात्राः श्रीमन् बालेभ्यः सः किं दत्तवान्. मुख्याध्यापकः बालेभ्यः अधिकानि क्रीडासाधनानि दत्तवान्. सः किञ्चित् धनमपि दत्तवान् अस्ति. एतदतिरिच्य अन्यत् किम् अपेक्षितम् इति भवन्तः वदन्तु. मुख्याध्यापकः बालेभ्यः अधिकानि क्रीडासाधनानि दत्तवान्. सः किञ्चित् धनमपि दत्तवान् अस्ति. एतदतिरिच्य अन्यत् किम् अपेक्षितम् इति भवन्तः वदन्तु. Headmaster, to the young children he has given many sports equipment and also some money. Besides this, if there is anything else you require, do let me know. प्रौढछात्राः अस्माकं प्रकोष्ठेभ्यः कक्षाभ्यः अधिकानि आसनानि आवश्यकानि. प्रौढछात्राः अस्माकं प्रकोष्ठेभ्यः कक्षाभ्यः अधिकानि आसनानि आवश्यकानि. Senior students, we need more benches in our classrooms. शिक्षिका बालानां कक्षाभ्यः पाठ्योपकरणानि आवश्यकानि. शिक्षिका बालानां कक्षाभ्यः पाठ्योपकरणानि आवश्यकानि. Female teacher, the children's classrooms require teaching materials. शिक्षकः सर्वेभ्यः बालेभ्यः क्रीडासाधनानि अत्यावश्यकानि. शिक्षकः सर्वेभ्यः बालेभ्यः क्रीडासाधनानि अत्यावश्यकानि. Male teacher, sports equipment is very essential for all the children. मुख्याध्यापकः अस्तु एताः अपेक्षाः सः पूरयिष्यति प्रायः. पुनः अपि
किमपि अपेक्षितं चेत् श्वः सूचयन्तु धन्यवादः। मुख्याध्यापकः अस्तु एताः अपेक्षाः सः पूरयिष्यति प्रायः। पुनः अपि किमपि अपेक्षितं चेत् श्वः सूचयन्तु धन्यवादः। Headmaster, all right, he will most likely fulfill these expectations. If there is anything else you need, inform me tomorrow. Thank you. सम्भाषण संस्कृतं वार्तावाहिनी। फोन पे नंबर 9849 64182। धन्यवादः। नमस्ते।